सुरेपां सुरेस्य जमु रं जमु रमस्यपां सुरे रमिति सापूरं अस्यपां सुरेपां सुरेस्य स्यपां सुरे पां सुरैति पां सुरे कर्माणि कर्माणि विष्णो विष्णो कर्माणि कर्माणि पश्यत पश्यत कर्माणि कर्माणि पश्यत पश्यत यतो यत पश्यत पश्यत यथा व्रतानि व्रतानि यतो यतो व्रतानि व्रतानि पद्मषे पद्मषे व्रतानि व्रतानि पद्मषे पद्मषेति पद्मषे रस्य युज्यो युज्यैन्द्रस्य युज्या युज्यः सखा सखा युज्यो युज्यः सखा